ॐ श्रीदुर्गादेव्यै नमः। अथ तन्त्रोक्तं रात्रिसूक्तम्। ॐ विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोरतुलां तेजसः प्रभुः। ब्रह्मोवाच त्वं स्वाहा त्वं सौधा त्वं हि वषट्कारः सौरात्मिका सुधातोमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुचार्या विशेषतः तौमेव संध्या सावित्री त्वं देवी जननी परा तव येतधार्येते विश्वं तव येतत् सर्जयेते जगत् तव येतत् पालयेते देवी त्वमतस्यन्ते च सर्वदा। विसरष्टो सरष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहर्तिरूपान्ते जगतो से जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवती महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रये विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरी त्वं हिरिस्त्वं बुद्धिर्बोधलक्षणा लज्जापुष्टिस्तथा तुष्टिस्त्वं शान्तिः शान्तिरेव च। खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणभुषुण्डी परिघायुधा सौम्या सोमयत्राशेष सोमये भयस्त्वतिसुन्दरी परापराणां परमा तवमेव परमेश्वरी। यच्च किञ्चित् कवचिद्वस्तु सदसद्वाखिलात्मके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा। यय्यातव्या जगतस्त्रष्टा जगत्पातीयति यो जगत् सोऽपि निद्रावशं नीतः कस्तवां स्तोतुमिहेश्वरः। विष्णुः शरीरग्रहणमहमीशान एव च कारितास्ते यतोतस्त्वां कः स्तोतुं शक्तिमान् भवेत्। सा त्वमित्थं प्रभावेः सवेरुद्धारेर्देवी संस्तुता मोहयेतो दुरादर्शा व असुरो मधुकेटवो प्रबोधं च जगत्स्वामी नियतामच्युतो लघु बोधस्य क्रियेतामस्य हन्तु मेतो महासुरो। ॐ श्रीरात्रिसूक्तं श्रीदुर्गार्पणमस्तु। ॐ श्रीदुर्गादेव्यै नमः।